गु्यो नम ओं गुरब्रह्म गुर्ष्णु गुर्देव महेशर गुस्ा परम ब्रह्म कस्म श्री गुला विद्यामूल गुरुवदूल गुरुमूर्ति मोक्षमूल गुरुर्व

सिा वृषिगण्य हृतम ब्रह्म आचार्य ूर्तये बीजस्यान्तरिवाङ्कुरो जगदिगम् प्राप्निर्विकल्पम् पुनः माया कल्पितदेशकालकलना वैचित्र्यचित्रीकृतम् मायावतीव विजृम्भयत्यपि महायोगी वयस्यैर्च्चया तस्मै श्रीगुरुमूर्तये त्याश्रितान् यस्साक्षात्कर्णान् भवेन्न पुनराग्द्धिर्निवाम्भो निधौ तस्मै श्रीगुरुमूर्तये न मदम् श्रीदक्षिणामूर्तये नाना चित्रकठो दरस्थितौ

स्त्रीबालाम्पमास्तुहमिति भ्रान्तापृसन्वादिनः मायाशक्तिविलास कल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न मदम् श्री दक्षिणामूर्तये हुग्रस्तदिवाकरेन्द्रसदृशो मायासमाचनात् सन्मात्रः करणोपसंहरिणतो योच्य शुद्धः पुमान् प्रागत् प्रबोधसमये यः प्रज्ञा तस्मै श्रीगुरुमूर्तये न मैदं श्रीदक्षिणामूर्तये बाल्याता दिशु तथा सर्वास्वस्ता स्वीता स्वनुमर्तमान तस्पुनम सदा स्वात्मा प्रकटीको भयदा मुद्रया बद्रया तस्म श्री गुरमूर्त नईदक्षिणाम मूर्त

इत्याभाति चराचराष्टकमिदम् यस्त्यैव मूर्त्यष्टकम् नान्यत् किञ्चन विद्यते विपृषतां यस्मात् परस्माद्विभोः तस्मै श्रीगुरुमूर्तये न म इदम् श्रीदक्षिणामूर्तये सर्वात्वं चिस्फुटीकृतमिदं यस्मादमुष्टिं శ్రీమద్చార్య విరచిత దక్షిణాం సంపూర్ణం అందరికి గురు పౌర్ణమి శుభాకాంక్షలు